जय श्रीमन्नारायण। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ एकविंशोऽध्यायः। श्रीशुक उवाच एतावानेव भूवलयस्य सन्निवेशप्रमाणलक्षणतो व्याख्यातः। एतेन हि दिवो मण्डलमानं तद्विद उपदिशन्ति यथा द्विदलयोर्निष्पावादीनां ते अन्तरेण अन्तरिक्षं तदुभयसन्धितं यन्मध्यगतो भगवान् तपतां पतिः तपन आतपेन त्रिलोकीं प्रतपति अवभासयति आत्मभासा स एष उदगयन दक्षिणायन वैश्वत संज्ञाभिर्मान्द्य शैघ्र्य समानाभिर्गतिभिः आरोहणावरोहण समानस्थानेषु यथा सवनम् अविपद्यमानो मकरादिषु राशिषु अहोरात्राणि दीर्घह्रस्वसमानानि विधत्ते। यदा मेषतुलयोर्वर्तते तदा होरात्राणि समानानि भवन्ति। यदा वृषभादिषु पंचसु च राशिषु चरति तदा हान्येव वर्धन्ते। ह्रसति च मासि मास्येकैका घटिका रात्रिषु। यदा वृश्चिकादिषु पंचसु वर्तते तदा होरात्राणि विपर्ययाणि भवन्ति। यावत् दक्षिणायनम् अहानि वर्धन्ते यावत् उदगयनं रात्रयः। एवं नवकोटय एकपञ्चाशल्लक्षाणि योजनानां मानसोत्तरगिरिपरिवर्तनस्य उपदिशन्ति। तस्मिन् ऐन्द्रीं पुरीं पूर्वस्मान् मेरोर्देवधानीं नाम दक्षिणतो यां संयमनीं नाम पश्चात् वारुणीं निम्लोचनीं नाम उत्तरतः सौम्यां विभावरीं नाम तासुदयमध्याह्नास्तमयनिशीथानीति भूतानां प्रवृत्तिनिवृत्तिनिमित्तानि समयविशेषेण मेरोश्चतुर्दिशं तत्रत्यानां दिवसमध्यङ्गत एव सदादित्यस्तपति सव्येनाचलं दक्षिणेन करोति। यत्रोदेति तस्यः समानसूत्रनिपाते निम्लोचति यत्र क्वचन स्यन्देनावितपति तस्य हैष समानसूत्रनिपाते प्रस्वापयति तत्र गतं न पश्यन्ति एतं समनुपश्येरन्। यदा चैन्द्र्याः पुर्याः प्रचलते पञ्चदशघटिकाभिर्यां सपादकोटिद्वयं योजनानां सार्धद्वादशलक्षाणि साधिकानि चोपयाति। एवं ततो वारुणीं सौम्याम् ऐन्द्रीं च पुनस्तथान्ये च ग्रहाः सोमादयो नक्षत्रैः सह ज्योतिश्चक्रे समभ्युद्यन्ति सह वा निम्लोचन्ति। एवं मुहूर्तेन 34,00,000 अष्टशताधिकानि सौरो रथस्त्रयीमयोऽसौ चतस्रिषु परिवर्तते पुरीषु। यस्यैकं चक्रं द्वादशारं सन्नेमि तृणाभिः संवत्सरात्मकं समामनन्ति तस्याक्षो मेरोर्मूर्धनि कृतो मानसोत्तरे कृतेतरभागो यत्र प्रोतं रविरथचक्रं तैलयन्त्रचक्रवद् भ्रमन्मानसोत्तरगिरौ परिभ्रमते। तस्मिन्नक्षे कृतमूलो द्वितीयोक्षस्तूयमानेन संमितस्तैलयन्त्राक्षवद् ध्रुवे कृतो परिभागः। रथनीडस्तु 37,00,000 रविरथयुगो यत्र हयाश्छन्दो नामानः सप्तारुणयोजिता वहन्ति देवमादित्यं। पुरस्तात् सवितुः अरुणः पश्चाच्च नियुक्तः सौत्ये कर्मणि किलास्ते। तथा बालखिल्या ऋषयोऽङ्गुष्ठपर्वमात्राः 60,000 पुरतः सूर्यं सूक्तवाकाय नियुक्ताः संस्तुवन्ति। तथान्ये च ऋषयो गन्धर्वाप्सरसो नागा ग्रामण्यो यातुधानाद्देवा इत्येकैकशो गणाः। 714 मासी भगवन्तं सूर्यम् आत्मानं नानानामानं पृथङ् नानानामानः पृथक् कर्मभिर्द्वन्द्वस उपासते। लक्षोत्तरं सार्धनवकोटियोजनपरिमण्डलं भूवलयस्य क्षणेन सगव्युत्युत्तरं 2,000 योजनानि स भुङ्क्ते। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिश्चक्रसूर्यरथमण्डलवर्णनं नाम एकविंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव।
वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ द्वाविंशोऽध्यायः। राजोवाच यदेतद् भगवता आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामतो राशीनाम् अभिमुखं प्रचलितं च प्रदक्षिणं भगवतोपवर्णितम् अमुस्य वयं कथम् अनुमिमीमहि इति। सहोवाच यथा कुलालचक्रेण भ्रमता सह भ्रमतां तदाश्रयाणां पिपीलिकादीनां गतिः अन्यैव प्रदेशान्तरेषु अपि उपलभ्यमानत्वात् एवं नक्षत्रराशिभिः उपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परिधावता सह परिधावमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां गतिः अन्यैव नक्षत्रान्तरे राश्यन्तरे च उपलभ्यमानत्वात् स एष भगवान् आदिपुरुष एव साक्षान् नारायणो लोकानां स्वस्तय आत्मानं त्रयीमयं कर्मविशुद्धिनिमित्तं कविभिरपि च वेदेन विजिज्ञास्यमानो द्वादशधा विभज्य षट्सु वसन्तादिषु ऋतुषु यथोपजोषमृतगुणान् विदधाति। तमेतमिह पुरुषास्त्रय्या विद्यया वर्णाश्रमाचारानुपथा उच्चावचैः कर्मभिः आम्नातैः योगवितानैश्च श्रद्धया यजन्तोऽञ्जसा श्रेयः समधिगच्छन्ति। अथ स एष आत्मा लोकानां द्यावा पृथिव्योरन्तरेण नभोवलयस्य कालचक्रगतो 12 मासान् भुङ्क्ते राशिसंज्ञान् संवत्सरावयवान् मासः पक्षद्वयं दिवा नक्तं चेति सपादर्क्षद्वयमुपदिशन्ति यावता षष्ठमं सम्भुञ्जीत स वै ऋतुरित्युपदिश्यते संवत्सरावयवः। अथ च यावतार्धेन नभो वीथ्यां प्रचरति तं कालमयनमाचक्षते। अथ च यावन्नभो मण्डलं सह द्यावा पृथिव्योर्मण्डलाभ्यां कार्त्स्नेन सह भुञ्जीत तं कालं संवत्सरं परिवत्सरम् इरावत्सरम् अनुवत्सरं वत्सरमिति भानोर्मान्द्य शैघ्र्य समगतिभिः समामनन्ति। एवं चन्द्रमा अर्कगवस्तिभ्य उपरिष्टात् लक्ष्ययोजनत उपलभ्यमानोर्कस्य संवत्सरभुक्तिं पक्षाभ्यां मासभुक्तिं सपादर्क्षाभ्यां दिनेनैव पक्षभुक्तिम् अग्रचारी द्रुततरगमनो भुङ्क्ते। अथ चापूर्यमाणाभिश्च कलाभिरमराणां क्षीयमाणाभिश्च कलाभिः पितॄणाम् अहोरात्राणि पूर्वपक्षा परपक्षाभ्यां वितन्वानः सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं 30 मुहूर्तैर्भुङ्क्ते। स एष षोडशकलः पुरुषो भगवान् मनोमयोन्नमयो मृतमयो देवपितृमनुष्यभूतपशुपक्षिसरीसृपविरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति। ततौ परिष्टात् 300,000 नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वरयोजितानि सह विजिताष्टाविंशतिः। ततौ परिष्टात् उशनात् 200,000 उपलभ्यते पुरतः पश्चात् सहैव वार्कस्य शैघ्र्यमान्द्य साम्याभिर्गतिभिः अर्कवच्चरति लोकानां नित्यदानुकूल एव प्रायेण वर्षयंश्चारेणानुमीयते सवृष्टिविष्टम्बग्रहोपशमनः। उशनसा बुधो व्याख्यातस्ततौ परिष्टात् 200,000 बुधः सोमसुत उपलभ्यमानः प्रायेण शुभकृद्यदार्काद् व्यतिरिच्येत तदातिवाताभ्रप्रायानावृष्ट्यादिभयमाशंसते। अत ऊर्ध्वमङ्गारकोऽपि योजनलक्षितद्वितय उपलभ्यमानस्त्रिभिः पक्षैरेकैकशो राशीन् 12 भुङ्क्ते। यदि न वक्रेणाभिवर्तते प्रायेण शुभग्रहो घसंसः। ततौ परिष्टात् 200,000 भगवान् बृहस्पतिरेकैकस्मिन् रासौ परिवत्सरं चरति। यदि न वक्रः स्यात् प्रायेणानुकूलो ब्राह्मणकुलस्य। ततौ परिष्टात् योजनलक्षद्वयात् प्रतीयमानः शनैश्चर एकैकस्मिन् रासौ 30 मासान् विलम्बमानः सर्वानेवानुपर्येति तावद्भिः अनुवत्सरैः प्रायेण हि सर्वेषाम् अशान्तिकरः। तत उत्तरस्मात् ऋषय 11,00,000 उपलभ्यन्ते य एव लोकानां समनुभावयन्तो भगवतो विष्णोर्यत् परमं पदं प्रदक्षिणं प्रक्रमन्ति। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिश्चक्रवर्णने 12वाध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने
प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण, गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ त्रयोविंशोऽध्यायः। श्रीशुक उवाच अथ तस्मात् परतस्त्रयोदशलक्षयोजनान्तरतो यत्तद्विष्णोः परमं पदम् अभिवदन्ति, यत्र महाभागवतो ध्रुव उत्तानपादिरग्निनेन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः सबहुमानं दक्षिणतः क्रियमाण इदानीमपि कल्पजीवीनाम् आजीव्य उपास्ति तस्येहानुभाव उपवर्णितः। स हि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रादीनाम् अनिमेषेणाव्यक्तब्रह्मसा भगवता कालेन भ्राम्यमाणानां स्थाणुरिवावष्टम्भ ईश्वरेण विहित सस्वत् अवभासते। यथा मेढिस्तम्भ आक्रमणपशवः संयोजितास्त्रिभिस्त्रिभिः सवनैर्यथास्थानं मण्डलानि चरन्ति, एवं भगणा ग्रहादय एतस्मिन् अन्तर्बहिर्योगेन कालचक्र आयोजिता ध्रुवमेवावलम्ब्य वायुनोदीर्यमाणा आकल्पान्तं परिचङ्क्रमन्ति। नवसि यथा मेघाः सेनादयो वायुवशः कर्मसारथय परिवर्तन्ते, एवं ज्योतिर्गणाः प्रकृतिपुरुषसंयोगानुगृहीताः कर्मनिर्मितगतयो भुवि न पतन्ति। केचन एतज्ज्योतिरनीकं शिशुमारसंस्थानेन भगवतो वासुदेवस्य योगधारणायाम् अनुवर्णयन्ति। यस्य पुच्छाग्रे वाक्शिरसः कुण्डलीभूतदेहस्य ध्रुव उपकल्पितस्तस्य लाङ्गूले प्रजापतिः अग्निरिन्द्रो धर्म इति पुच्छमूले धाता विधाता च कट्यां सप्तर्षयः। तस्य दक्षिणावर्तकुण्डलीभूतशरीरस्य यानि उदगयनानि दक्षिणपार्श्वे तु नक्षत्राणि उपकल्पयन्ति, दक्षिणायनानि तु सव्ये। यथा शिशुमारस्य कुण्डलाभोगसन्निवेशस्य पार्श्वयोः उभयोः अपि अवयवाः समसंख्या भवन्ति। पृष्ठे त्वजवीथि आकाशगङ्गाचोदरतः पुनर्वसुपुष्यौ दक्षिणवामयोः श्रोण्योरार्द्राश्लेषे च दक्षिणवामयोः पश्चिमयोः पादयोः अभिजित उत्तराषाढे दक्षिणवामयोर्नासिकयोर्यथासङ्ख्यं श्रवणपूर्वाषाढे दक्षिणवामयोर्लोचनयोर्धनिष्ठा मूलं च दक्षिणवामयोः कर्णयोर्मगादीनि अष्टनक्षत्राणि दक्षिणायनानि वामपार्श्ववङ्क्रिषु युञ्जीत, तथैव मृगशीर्षादीनि उदगयनानि दक्षिणपार्श्ववङ्क्रिषु प्रातिलोम्येन प्रयुञ्जीत। शतविशा ज्येष्ठे स्कन्धयोर्दक्षिणवामयोर्न्यसेत्। उत्तराहनावगस्तिरधराहनौ यमो मुखेषु चाङ्गारकः शनैश्चर उपस्थे। बृहस्पतिः ककुदी वक्षस्यादित्योहृदये नारायणो मनसि चन्द्रो नाभ्याम् उशनास्तनयोरश्विनौ बुधः प्राणापानयो राहुर्गले केतवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः। एतदु हैव भगवतो विष्णोः सर्वदेवतामयं रूपम् अहरः सन्ध्यायां प्रयतो भाग्यतो निरीक्ष्यमाण उपतिष्ठेत। नमो ज्योतिर्लोकाय कालायनाय अनिमिषां पतये महापुरुषाय अभिधीमहीति। ग्रहर्क्षतारामयमादिदैविकं पापापहं मन्त्रकृतां त्रिकालं नमस्यतः स्मरतो वा त्रिकालं नश्येत तत्कालजमासु पापं। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे शिशुमारसंस्थावर्णनं नाम त्रयोविंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव।
हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच अधस्तात् सवितुर्योजनायुतेश्वर भानुर्नक्षत्रवच्चरति इत्येके योऽसावमरत्वं ग्रहत्वं चालभत भगवदनुकम्पया स्वयम् असुरापसदः सैंहिकेयो यतदर्हस्तस्य तात जन्मकर्माणि चोपरिष्टाद् वक्ष्यामः। यददस्तरणेर्मण्डलं प्रतपतस्तद्विस्तरतो योजनायुतमाचक्षते 12,000 सोमस्य 13,000 राहोर्यः पर्वणि तद्व्यवधानकृद्वैरानुबन्धः सूर्याचन्द्रमसो अभिधावति। तन्निशम्य उभयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दैतम् अस्त्रं तत्तेजसा दुर्विसहं मुहुः परिवर्तमानम् अभ्यवस्थितो मुहूर्तमुद्विजमानश्चकितहृदय आरादेव निवर्तते तदुपरागमिति वदन्ति लोकाः। ततः अधस्तात् सिद्धचारणविद्याधराणां सदनानि तावन्मात्र एव। ततः अधस्ताद् यक्षरक्षः पिशाचप्रेतभूतगणानां विहाराजिरमन्तरिक्षं यावद्वायुः प्रभाति यावन्मेघा उपलभ्यन्ते। ततः अधस्तात् शतयोजनान्तर इयं पृथिवी यावत् हंसभासस्य न सुपर्णादयः पतत्रिप्रवरा उत्पतन्तीति उपवर्णितं भूमेर्यथा सन्निवेशावस्थानमवनेरप्यधस्तात् सप्तभूविवरा एकैकशो योजनायुतान्तरेण यामविस्तारेणोपक्लिप्ता अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालमिति। एतेषु हि बिलस्वर्गेषु स्वर्गात् अपि अधिककामभोगैश्वर्यानन्दभूतिविभूतिभिः सुसमृद्धभवनोद्यानक्रीडविहारेषु दैत्यदानवकाद्रवेय नित्यप्रमुदितानुरक्तकलत्रापत्यबन्धुसुहृदनुचरा गृहपतय ईश्वरादपि अप्रतिहतकामा मायाविनोदा निवसन्ति। येषु महाराजमयेन मायाविना विनिर्मिताः पुरो नानामणिप्रवरप्रवेकविरचितविचित्रभवनप्राकार गोपुरसभा चैत्यचत्वरायतनादिभिः नागासुरमिथुनपारावत सुखसारिका किरणकृत्रिमभूमिभिर्विवरेश्वरगृहोत्तमैः समलङ्कृताश्चकासति। उद्यानानि चातितरां मन इन्द्रियानन्दिभिः कुसुमफलस्तवक सुभगकिसलया वनतरुचिरविटपविटपिनां लताङ्गालिङ्गितानां श्रीभिः समिथुनविविधविहङ्गम जलाशयानाम् अमलजलपूर्णानां रसकुलोल्लङ्घनक्षुभित नीरजकुमुदकुवलय कल्हार नीलोत्पललोहितशतपत्रादिवनेषु कृतनिकेतनानाम् एकविहाराकुलमधुरविविध स्वनादिभिः इन्द्रियोत्सवैः अमरलोकश्रियमतिसहितानि यत्र भावनभयमहोरात्रादिभिः कालविभागैः उपलक्ष्यते यत्र हि महाहि प्रवरशिरोमणयः सर्वं तमः प्रबाधन्ते न वा एतेषु वसतां दिव्यौषधिरसरसायनान्नपानस्नानादिभिः आधयो व्याधयो बलीपलितजरादयश्च देहवैवर्ण्य दौर्गन्ध्यस्वेदक्लमग्लानिरिति वयोवस्थाश्च भवन्ति। न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युर्विना भगवत्तेजसश्चक्रापदेशात् यस्मिन् प्रविष्टे सुरवधूनां प्रायः पुंसवनानि भयादेव स्रवन्ति पतन्ति च। अथातले मयपुत्रो सुरो बलो निवसति येन हवा ये सृष्टाः षण्णवतिर्मायाः काश्चनाद्यापि मायाविनो धारयन्ति यस्य च जृम्भमाणस्य मुखतस्त्रयः स्त्रीगणा उदपद्यन्त स्वैरिण्यः कामिन्यः पुंसल्य इति या वै विलायनं प्रविष्टं पुरुषं रसेन हाटकाख्येन साधयित्वा स्वविलासावलोकनानुरागस्मितसंलापोपगूहनादिभिः स्वैरं किल रमयन्ति यस्मिन् उपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहम् इति अयुतमहागजबलम् आत्मानम् अभिमन्यमानः कथ्यते मदान्ध इव। ततः अधस्ताद्वितले हरो भगवान् हाटकेश्वरः स्वपार्षदभूतगणावृतः प्रजापतिसर्गोपबृंहणाय भवो भवान्या सह मिथुनीभूत आस्ते
यतः प्रवृत्ता सरित्प्रवरा हाटकी नाम भवयोर्वीर्येण यत्र चित्रभानुर्मातरिस्वना समिध्यमान ओजसा पिबति तन्निष्ठितं हाटकाख्यं सुवर्णं भूषणेनासुरेन्द्रावरोधेषु पुरुषाः सह पुरुषीभिर्धारयन्ति। ततः अधस्तात् सुतले उदारस्रवाः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेन अदितेर्लब्धकायो भूत्वा बटुवामनरूपेण पराक्षिप्तलोकत्रयो भगवदनुकम्पयैव पुनः प्रवेशिता। इन्द्रादिषु अविद्यमानया सुसमृद्धया श्रिया अभिजुष्टः स्वधर्मेण आराधयंस्तमेव भगवन्तम् आराधनीयम् अपगतसाध्वस आस्तेऽधुनापि। नो एवैतत् साक्षात्कारो भूमिदानस्य यत्तत् भगवति अशेषजीवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवे तीर्थतमे पात्र उपपन्ने परया श्रद्धया परमादरसमाहितमनसा सम्प्रतिपादितस्य साक्षात् अपवर्गद्वारस्य यद्बिलनिलयैश्वर्यम् यस्य हवावच्छुतपतनस्प्रस्खलनादिषु विवशः सकृन्नामाभिगृह्णन् पुरुषः कर्मबन्धनम् अंजसा विधुनोति यस्य हैव प्रतिपादनं मुमुक्षवो अन्यथैवोपलभन्ते। तद्भक्तानाम् आत्मवतां सर्वेषाम् आत्मनि आत्मता आत्मतयैव न वै भगवान् नूनममुष्यानुजग्राह यदुत पुनरात्मानुस्मृतिमोषणं मायामयभोगैश्वर्यमेवातनुतेति। यत्तद्भगवता नदिगतान्योपायेन याच्याच्छलेनापरितस्वशरीरावशेषितलोकत्रयो वरुणपाशैश्च सम्प्रति मुक्तो गिरिदर्यां चापविद्ध इति होवाच। नूनं बतायं भगवान् अर्थेषु न निष्णातो योषावेन्द्रो यस्य सचिवो मन्त्राय वृत एकान्ततो बृहस्पतिस्तमतिहाय स्वयमुपेन्द्रेणात्मानम् अयाचत। आत्मनश्चाशिषो नो एव तद्दास्यमतिगम्भीरवयसः कालस्य मन्वन्तरपरिवृत्तं कियल्लोकत्रयमिदं। यस्यानुदास्यमेवास्मत्पितामहः किल बभ्रे न तु स्वपित्र्यं यदुता कुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरी। तस्य महानुभावस्यानुपथममृजितकषाय को वास्मद्विधः परिहीण भगवद् अनुग्रह उपजिगमिषतीति। तस्यानुचरितमुपरिष्टाद् विस्तरिष्यते। यस्य भगवान् स्वयम् अखिलजगद्गुरुर्नारायणो द्वारिकदापाणिः अवतिष्ठते निजजनानुकम्पितहृदयो येनाङ्गुष्ठेन पदादशकन्दरो योजनायुतायुतं दिग्विजय उच्चाटितः। ततोऽधस्तात्तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशं चिकीर्षुणा निर्दग्धस्वपुरत्रयस्तत्प्रसादाल्लब्धपदो मायाविनाम् आचार्यो महादेवेन परिरक्षितो विगतसुदर्शनभयो महीयते। ततोऽधस्तात् महातले काद्रवेयाणां सर्पाणां नैकशिरसां क्रोधवशो नाम गणः कुहक तक्षक कालीय सुषेणादिप्रधानां महाभोगवन्तः पतत्रिराजाधिपतेः पुरुषवाहाद् अनवरतम् उद्विजमानाः स्वकलत्रापत्य सुहृत्कुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति। ततोऽधस्तादर्शातले दैत्येया दानवाः पणयो नाम निवातकवचाः कालेया हिरण्यप्रवासिन इति विबुधप्रत्यनीका उत्पत्त्या महौजसो महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव तेजसा प्रतिहतबलावलेपा विलेशया इव वसन्ति एवै शरमयेन्द्रदूत्या वाग्भिर्मन्त्रवर्णाभिः इन्द्राद् बिभ्यति। ततोऽधस्तात् पाताले नागलोकपतयो वासुकी प्रमुखाः शङ्खकुलिकमहाशङ्ख श्वेत धनञ्जय धृतराष्ट्र शङ्खचूड कम्बलाश्वतर देवदत्तादयो महाभोगिनो महामर्षा निवसन्ति। येषामो हवै 5-7-10-शतसहस्रशीर्षाणां फणासु विरचिता महामणयो रोचिष्णवः पातालविवरतिमिरनिकरं स्वरोचिषा विधमन्ति। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे राह्वादिस्थितिबिलस्वर्गमर्यादानिरूपणं नाम चतुर्विंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव।
अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ पंचविंशोऽध्यायः। श्रीशुक उवाच तस्य मूलदेशे 30 योजनसहस्रान्तर आस्ते या वै कला भगवतस्तामसी समाख्यातानन्त इति सात्वतीया द्रष्टृदृश्ययोः सङ्कर्षणम् अहम् इति अभिमानलक्षणं यं सङ्कर्षणम् इत्याचक्षते। यस्येदं क्षितिमण्डलं भगवतो अनन्तमूर्तेः सहस्रशिरस एकस्मिन्नेव शीर्षणि ध्रियमाणं सिद्धार्थ इव लक्ष्यते। यस्य हवा इदं कालेनोपसञ्जिहिर्सतोमर्षविरचितरुचिरभ्रमद्भ्रुवोरन्तरेण साङ्कर्षणो नाम रुद्र एकादशव्यूहस्त्र्यक्षस्त्रिशिखं शूलम् उत्तम्बयन् उदतिष्ठते। यस्याङ्घ्रिकमलयुगलारुणविशदनखमणिसण्डमण्डलेषु अहिपतयः सहसा तुतर्षवैः एकान्तभक्तियोगेन अवनमन्तः स्ववदनानि परिस्फुरत्कुण्डलप्रभामण्डितगण्डस्थलानि अतिमनोहराणि प्रमुदितमनसः खलु विलोकयन्ति। यस्यैव हि नागराजकुमार्य आशीष आशासानाः सार्वङ्गवलय विलसित विशद विपुल धवल सुभग रुचिर भुजरजतस्तम्भेषु अगुरुचन्दन कुङ्कुम पङ्कानुलेपेन अवलिम्बमानाः तदभिमर्शनोन्मथित हृदय मकरध्वजावेश रुचिर ललितस्मितास्तदनुराग मद मुदित मद विगुरुणितारुण करुणावलोकनयन बदनारविन्दं सव्रीडं किल विलोकयन्ति। स एव भगवान् अनन्तोऽनन्तगुणार्णव आदिदेव उपसंहृतामर्षरोषवेगो लोकानां स्वस्तय आस्ते। ध्यायमानः सुरासुरोरगसिद्धगन्धर्वविद्याधरमुनिगणैः अनवरतमदमुदितविकृतविह्वललोचनः सुललितमुखरिकामृतेनाप्यायमानः स्वपार्षदविबुधयूथपतीन् अपरिम्लानरागनवतुलसिका मोदमध्वासवेन माद्यन्मधुकरभ्रातमधुरगीतश्रियं वैजयन्तीं स्वां वनमालां नीलवासा एककुण्डलो हलककुदि कृतसुभगसुन्दरभुजो भगवान् माहेन्द्रो वारणेन्द्र इव काञ्चनीं कक्ष्यामुदारलीलो बिभर्ति। य एष एवम् अनुसृतो ध्यायमानो मुमुक्षूणाम् अनादिकालकर्मवासनाग्रथितम् अविद्यामयं हृदयग्रन्थिं सत्वरजस्तमोमयम् अन्तर्हृदयं गत आसु निर्भिनत्ति तस्यानुभावान् भगवान् स्वायम्भुवो नारदः सह तुम्बुरणा सभायां ब्रह्मणः संश्लोकयामास। उत्पत्तिस्थितिलयहेतवोऽस्य कल्पाः सत्त्वाद्याः प्रकृतिगुणा यदीक्षया सन् यद्रूपं ध्रुवमकृतं यदेकमात्मन्नानाधात् कथमुहभेद तस्य वर्त्मा। मूर्तिं नः पुरुकृपया बभार सत्वं संशुद्धं सदसदिदं विभाति यत्र यल्लीलां मृगपतिराददेन वद्याम् आदातुं स्वजनमनां स्युदारवीर्यः। यन्नाम श्रुतमनुकीर्तयेत् अकस्मात् आर्तो वा यदि पतितः प्रलम्भनाद् वा हान्त्यं हस्सपदि नृणाम् अशेषमन्यं कंसेसाद् भगवत आश्रयेन मुमुक्षुः। मूर्धन्यर्पितमणुवत् सहस्रमूर्ध्नो भूगोलं सगिरिसरित्समुद्रसत्त्वम् आनन्त्यादनिमितविक्रमस्य भूम्नः को वीर्याण्यदि गणयेत् सहस्रजिह्वः। एवं प्रभावो भगवान् अनन्तो दुरन्तवीर्योरुगुणानुभावः। मूले रसाया स्थितात्मतन्त्रो यो लीलयाक्ष्मां स्थितये बिभर्ति। एता हे वेह नृभिः उपगन्तव्या गतयो यथा कर्म विनिर्मिता यथोपदेशम् अनुवर्णिताः कामान् कामयमानैः। एतावतीर्हि राजन् पुंसा प्रवृत्तिलक्षणस्य धर्मस्य विपाकगतया उच्चावचा विसदृशा यथा प्रश्नं व्याचख्ये किमन्यत् कथयाम इति। हरिः ओं तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भूविवरविद्युपवर्णनं नाम पंचविंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ षड्विंशोऽध्यायः। राजोवाच महर्ष एतद्वैचित्र्यं लोकस्य कथमिति। ऋषिरुवाच त्रिगुणत्वात् कर्तुः श्रद्धया कर्मगतयः पृथग्विधाः सर्वा एव सर्वस्य तारतम्येन भवन्ति। अथेदानीं प्रतिषिद्धलक्षणस्य धर्मस्य तथैव कर्तुः श्रद्धाया वैसादृश्यात् कर्मफलं विसदृशं भवति। या ह्यनाद्य विद्यया कृतकामानां तत्परिणामलक्षणाः श्रुतयः सहस्रशः प्रवृत्तास्तासां प्राचुर्येणानुवर्णयिष्यामः। राजोवाच नरका नाम भगवन् किं देशविशेष अथवा बहिस्त्रिलोक्या आहुस्विद् अन्तराल इति। ऋषिरुवाच अन्तराल एव त्रिजगत्यास्तु दिशि दक्षिणस्याम् अधस्तात् भूमेरुपरिष्टात् च जलाद्यस्याम् अग्निस्वात्तादयः पितृगणादिशि स्वानां गोत्राणां परमेण समाधिना सत्या एवाशिष आशासाना निवसन्ति। यत्र हवाव भगवान् पितृराजो वैवस्वतः स्वविषयं प्रापितेषु स्वपुरुषैर्जन्तुषु सम्परेतेषु यथा कर्मावद्यं दोषमेवानुलङ्घित भगवच्छासनः सगणोद्दमं धारयति। तत्र हैके नरकानेकविंशति गणयन्ति अथ तांस्ते राजन्नाम रूपलक्षणतोऽनुक्रमिष्यामः। तामिस्रः अन्ततामिस्रः रौरवः महारौरवः कुम्भीपाकः कालसूत्रम् असिपत्रवनं सूकरमुखम् अन्धकूपः कृमिभोजनः सन्दंसः तप्तसूर्मी वज्रकण्टक साल्मली वैतरणी पूयोदः प्राणरोधो विशसनं लालाभक्षः सारमेयादनम् अवीचिः अयः पानमिति। किञ्च क्षारकर्दमो रक्षोगणभोजनः शूलप्रोतो दन्दसूकः अवटनिरोधनः पर्यावर्तनः सूचीमुखम् इति 28 विविधयातना भूमयः। तत्र यस्तु परवित्तापत्यकलत्राणि अपहरति स हि कालपाशबद्धो यमपुरुषैः अतिभयानकैः तामिश्रे नरके बलात् निपात्यते। अनशनानुदपानदण्डताडनसन्तर्जनादिभिः यातनाभिर्यात्यमानो जन्तुः यत्र कस्मलमासादित एकदैव मूर्छामुपयाति तामिश्रप्राये। एवं एव अन्धतामिश्रे यस्तु वञ्चयित्वा पुरुषं दारादीन् उपयुङ्क्ते यत्र शरीरे निपात्यमानो यातनास्तो वेदनया नष्टमतिर्नष्टदृष्टिश्च भवति यथा वनस्पतिर्वृच्यमानं मूलस्तस्मात् अन्धतामिश्रं तमुपदिशन्ति। यस्त्विह वा एतद् अहम् इति ममेदम् इति भूतद्रोहेण केवलं स्वकुटुम्बमेवानुदिनं प्रपुष्णाति स तदिह विहाय स्वयमेव तद् अशुभेन रौरवे निपतति। एत्विह यथैवामुना विहिंसिता जन्तवः परत्र यमयातनामुपगतं त एव रुरवो भूत्वा तथा तमेव विहिंसन्ति। तस्मात् रौरवमित्याहुः रुरुरिति सर्पादतिक्रूरसत्त्वस्यापदेशः। एवमेव महारौरवो यत्र निपतितं पुरुषं क्रव्यादा नाम रुरवस्तं क्रव्येण घातयन्ति यः केवलं देहं भरः। यस्त्विह वा उग्रः पशून् पक्षिणो वा प्राणत उपरन्धयति तम अपकरुणं पुरुषादैरपि विगर्हितम् अमुत्रयमानुचराः कुम्भीपाके तप्ततैले उपरन्धयन्ति। यस्त्विह पितृविप्रब्रह्मधृक् सकालसूत्रसंज्ञके नरके अयुतयोजनपरिमण्डले ताम्रमये तप्तखले उपर्यदस्ताद् अग्न्यर्काभ्याम् अतितप्यमाने विनिवेशितः क्षुत्पिपासाभ्यां च दह्यमानान्तर्बहिःशरीर आस्ते शेते चेष्टते अवतिष्ठति परिधावति च यावन्ति पशुरोमाणि तावद्वर्षसहस्राणि। यस्त्विह वै निजवेदपथात् अनापदि अपगतः पाखण्डं चोपगतः तम् असिपत्रवनं प्रवेश्य कसया प्रहरन्ति तत्र हासावितस्ततो धावमान
उभयतो धारैस्तालवनासिपत्रैश्छिद्यमान सर्वांगो हाहतोऽस्मीति परमया वेदनया मूर्छितः पदे पदे निपतति स्वधर्मः पाखण्डानुगतं फलं भुङ्क्ते यस्त्विह वै राजा राजपुरुषो वा अदण्डे दण्डं प्रणयति ब्राह्मणे वा शरीरदण्डं स पापीयान् नरके अमुत्रसुकरमुखे निपतति तत्रातिबलैर्विनिपिष्यमाणा वयवो यथैवेहेक्षुखण्ड आर्तस्वरेण स्वनयन् क्वचिन् मूर्छितः कस्मलमुपगतो यथैवेह दृष्टदोषा उपरुद्धाः यस्त्विह वै भूतानां ईश्वरोपकल्पितवृत्तीनाम् अविविक्तपरव्यथानां स्वयं पुरुषोपकल्पितवृत्तिर्विविक्तपरव्यथो व्यथाम् आचरति स परत्रान्दकूपे तदभिद्रोहेण निपतति तत्र हासो तैर्जन्तुभिः पशुमृगपक्षिसरीसृपैर्मशकयूका मत्कुणमक्षिकादिभिरेके चाभिद्रुग्धास्तैः सर्वतोभिद्रुह्यमाणस्तमसि विहतनिद्रा निर्वृतिरलब्धावस्थानः परिक्रामति यथा कुशरीरे जीवः यस्त्व्यवा असंविभज्या स्नाति यत्किञ्च नोपनतमनिर्मितपञ्चयज्ञो वायस संस्तुतः स परत्र कृमिभोजने नरकाधमे निपतति तत्र शतसहस्रयोजने कृमिकुण्डे कृमिभूतः स्वयं कृमिभिरेव भक्ष्यमाणः कृमिभोजनो यावत्तदप्रत्ताप्रहुतादः अनिर्वेशमात्मानं यातयते यस्त्विह वै स्तेन बलाद्वा हिरण्यरत्नादीनि ब्राह्मणस्य वापहरति अन्यस्य बानापदि पुरुषस्तम् अमुत्रराजन् यमपुरुष अयस्मयैः अग्निपिण्डैः समदंसयित्वचि निष्कुसन्ति यस्त्व्यवा अगम्यां स्त्रियम् अगम्यं वा पुरुषं योषित अभिगच्छति तावमुत्रकषया ताडयन्तस्तिग्मया शूर्म्या लोहमय्या पुरुषमालिङ्गयन्ति स्त्रियं च पुरुषरूपया शूर्म्या यस्त्विह वै सर्वाभिगमः तम् अमुत्रनिरये वर्तमानं वज्रकण्टकशाल्मलीमारोप्य निष्कर्षन्ति ये त्विह वै राजन्य राजपुरुषा वा अपाखण्डा धर्मसेतुन् विन्दन्ति ते सम्परेत्य वैतरण्यां निपतन्ति भिन्नमर्यादास्तस्यां निरयपरिखाभूतायां नद्यां यादो गणैरितस्ततो भक्ष्यमाणा आत्मना न वियुज्यमानाश्चासुभिरुह्यमानाः स्वाघेन कर्मपाकमनुस्मरन्तो भिण्मूत्रपूयशोणित केशनखास्तिमेदो मांसवसावाहिन्यामुपतप्यन्ते ये त्विह वै वृषलीपतयो नष्टशौचाचारनियमास्त्यक्तलज्जाः पशुचर्यां चरन्ति ते चापि प्रेत्य पूयबिण्मूत्रश्लेष्ममलापूर्णार्णवे निपतन्ति तदेवातिबीभत्सितम् अश्नन्ति ये त्विह वै स्वगर्दभपतयो ब्राह्मणादयो मृगया विहार अतीर्थे च मृगान् निघ्नन्ति तानपि सम्परेतान् लक्ष्यभूतान् यमपुरुषा इषुभिर्विध्यन्ति ये त्विह वै दाम्बिका दम्भयज्ञेषु पशून् विशसन्ति तान् अमुस्मिन् लोके वैशसे नरके पतितान् निरयपतयो यातयित्वा विशसन्ति यस्त्विह वै सवर्णां भार्यां द्विजो रेतः पाययति काममोहितस्तं पापकृतम् अमुत्र रेतः कुल्यायां पातयित्वा रेतः सम्पाययन्ति ये त्विह वै दस्युभोग्निदा गरदा ग्रामान् सार्थान् वा विलुम्पन्ति राजानो राजभटा वा स्तांश्चापि हि परेत्य यमदूता वज्रदंष्ट्रास्वानः सप्तशतानि विंशतिश्च सरभशं खादन्ति यस्त्विह वा अनृतं वदति साक्षे द्रव्यविनिमये दाने वा कथञ्चित् स वै प्रेत्य नरके बीचिमत्यधः शिरा निर्वकाशे योजनशतोच्छ्रायात् गिरिमूर्ध्नः सम्पाद्यते यत्र जलमिव स्थलमस्मस्पृष्टमवभासते तदबीचिमत्तिलसो विशीर्यमाणशरीरो न म्रियमाणः पुनरारोपितो निपतति यस्त्विह वै विप्रो राजन्यो वैश्यो वा सोमपीठस्तत्करत्रम्बासुरां व्रतस्थोऽपि वा पिबति प्रमादतः तेषां निरयं नीतानाम् उरसि पदाक्रम्यास्ये वह्निना द्रवमाणं कार्ष्णायसं निषिञ्चन्ति अथ च यस्त्विह वा आत्मसम्भावनेन स्वयं अधमो जन्मतपो विद्याचारवर्णाश्रमवतो वरीयसो न बहुमन्येत स मृतक एव मृत्वा क्षारकर्दमे निरयेवाक्षिरा निपातितो दुरन्ता यातना ह्यश्नुते ये त्विह वै पुरुषाः पुरुषमेधेन यजन्ते याश्च स्त्रियो नृपशून् खादन्ति तांश्च ते पशव इव निहता यमसदने यातयन्तो रक्षोगणाः सौनिका इव स्वदिति नाबदाया सृक् पिबन्ति नृत्यन्ति च गायन्ति च ऋष्यमाणा यथेह पुरुषादाः ये त्विह वा अनागसोरण्ये ग्रामे वा वैश्रम्भकैरुपसृतानाम् उपविश्रम्भय्य जिजीविषून् शूलसूत्रादिषु उपप्रोतान् क्रीडनकतया यातयन्ति तेऽपि च प्रेत्य यमयातनासु शूलादिषु प्रोतात्मानः क्षुत्रिभ्यां चाविहताः कङ्कपटादिभिश्चेतः ततस्तिग्मतुण्डैराहन्यमाना आत्मसमलं स्मरन्ति।
एत्विह वै भूतानि उद्बीजयन्ति नरा उल्बणस्वभावा यथा दन्दसूकास्तेऽपि प्रेत्य नरके दन्दसूकाख्ये निपतन्ति यत्र नृपदन्दसूकाः पञ्चमुखाः सप्तमुखा उपसृत्य ग्रसन्ति यथा विदेशयान् एत्विह वा अन्धाबटकुसूलगुहादिषु भूतानि निरुन्धन्ति तथा मुत्र ते स्वेवोपवेश्य सगरेण बह्निना धूमेन निरुन्धन्ति यस्त्विह वा अतिथीन् अभ्यागतान् वा गृहपतिः असकृत् उपगतमन्युर्दिधक्षुरिव पापेन चक्षुषा निरीक्षते तस्य चापि निरये पापदृष्टे रक्षिणी वज्रतुण्डा गृध्राः कङ्ककाकबटादयः प्रसह्योरुबलात् उत्पाटयन्ति यस्त्विह वा आढ्याभिमतिरहङ्कृतिस्तिर्यक्प्रेक्षण सर्वतो विविशङ्की अर्थव्ययनाशचिन्तया परिशुष्यमाणहृदयवदनो निर्वृतिमनवगतो ग्रह इवार्थमविरक्षति स चापि प्रेत्य तदुत्पादनोत्कर्षणसंरक्षणसमलग्रहः शूचीमुखे नरके निपतति यत्र वित्तग्रहं पापपुरुषं धर्मराजपुरुषा बायका इव सर्वतोऽङ्गेषु सूत्रैः परिवयन्ति एवं विधा नरकायमालये सन्ति शतशः सहस्रशः तेषु सर्वेषु च सर्व एवाधर्मवर्तिनो ये केचित् इहोदिता अनुदिताः चावनिपते पर्यायेण विशन्ति तथैव धर्मानुवर्तिन इतरत्र इह तु पुनर्भवे त उभयशेषाभ्यां निविशन्ति निवृत्तिलक्षणमार्ग आदावेव व्याख्यातः एतावानेवाण्डकोशो यश्चतुर्दशधा पुराणेषु विकल्पित उपगीयते यत्तद् भगवतो नारायणस्य साक्षान् महापुरुषस्य स्थविष्ठं रूपम् आत्ममायागुणमयम् अनुवर्णितम् आदृतः पठति शृणोति श्रावयति स उपगेयं भगवतः परमात्मनः अग्राह्यमपि श्रद्धा भक्तिविशुद्धबुद्धिर्वेद श्रुत्वा स्थूलं तथा सूक्ष्मं रूपं भगवतो यतिः स्थूले निर्जितमात्मानं शनैः सूक्ष्मं धिया नयेद् इति भूद्वीपवर्षसरिदद्रिनभः समुद्रपातालदिङ्नरकभागणलोकसंस्था गीता मया तव नृपाद्भुतमीश्वरस्य स्थूलं वपुः सकलजीवनिकाय धाम भूद्वीपवर्षसरिदद्रिनभः समुद्रपातालदिङ्नरकभागणलोकसंस्था गीता मया तव नृपाद्भुतमीश्वरस्य स्थूलं वपुः सकलजीवनिकाय धाम हरिः ओम तत्सत् श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां पञ्चमस्कन्धे नरकानुवर्णनं नाम षड्विंशोऽध्यायः इति पञ्चमस्कन्धः समाप्तः। हरिः ओम तत्सत् श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय श्रीमन्नारायण। भज श्रीमन नारायण प्यारा, भज श्रीमन नारायण प्यारा, भज श्रीमन नारायण प्यारा, भज श्रीमन नारायण प्यारा। नारायण को नाम लिएरा, नारायण को नाम लिएरा, नारायण भन प्यारा हो। भज श्रीमन नारायण प्यारा, भज श्रीमन नारायण प्यारा, भज श्रीमन नारायण प्यारा, भज श्रीमन नारायण प्यारा। जानु छ कहाँ लानु छ के जान छते ही नहीं ल्याए को छजे। जानु छ कहाँ लानु छ के जान छते ही नहीं ल्याए को छजे। तेरो रमेरो घमंड छोड़ो, तेरो रमेरो
घमंड छोड़ो नारायण भन प्यारा हो भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा। पहिले जे भयो राम्रो नै भयो पछि जे हुन्छ राम्रो नै हुन्छ। पहिले जे भयो राम्रो नै भयो पछि जे हुन्छ राम्रो नै हुन्छ। व्यर्थमा चिन्ता किन गर्छौ प्राणी व्यर्थमा चिन्ता किन गर्छौ प्राणी नारायण छन् सहारा हो भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा। जति बाँकी छ जिउन जिन्दगी जति बाँकी छ जिउन जिन्दगी लोभ र मोहमा नराख बन्दगी। जति बाँकी छ जिउन जिन्दगी लोभ र मोहमा नराख बन्दगी। समर्पण गरौँ प्रभुमा जीवन समर्पण गरौँ प्रभुमा जीवन नारायण छन् सहारा हो भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा। नारायण को नाम लिएरा नारायण को नाम लिएरा नारायण भन प्यारा हो भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण प्यारा भज श्रीमन नारायण